देवस्थानि धर्माणि प्रथमान्यासन्नः केहनातं महिमानः सदन्त यत्र पूर्वे सात्याः सन्ति देवाः हरि ओं राजाधिराजाय प्रसय्यसायिने नमो वयं वैश्वराय कूर्महे समे कामान् कामकामाय मह्यं कामेश्वरो वैश्वरो ददातु कुबेराय वैश्वरणाय महाराजाय नमः स्वस्ति साम्राज्यं भोज्यं स्वराज्यं वैराज्यं पारमेष्ठ्यं राज्यं महाराज्यमाधिपत्यमयं समन्तवर्यायि शात सार्वभौम सर्वायुर्यान्तादात्तरादात्मभ्ये समुद्रपर्यन्ताय एकराडिले तदप्यस्य श्लोको अभिगीतो मरुता परिवेष्टारो मरुतस्यावसङ्गिरिये आगच्छतस्य कामप्रे विश्वे देवा सवासवैति हरि ओम् एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् हरि ओम् महालक्ष्मी च विद्महे विष्णु पत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् हरि ओम् आञ्जन्याय विद्महे वायुपुत्राय धीमहि तन्नो